य एतावन्तश्च भूयाग्निहस्तोरुद्र वितस्तिरे तेजसा गुंसाश्रयोदने वतन्वानि तन्मसि मस्पुत्रेभ्यो देवीजयकान्वर्षविषवः तेभ्यो दशप्रातदशशिनारसप्रतीतदशोनीतिदशद्वाः तेभ्यो नमस्ते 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 नागमानस्तानागस्तवेखा गम्यतमः मस्पुत्रेभ्यो नन्दलिख्यते अन्वादविषवः स्तेभ्यो दश प्राचदश दक्षिणं दश प्रदे जरदशो ते दर्दशोर्ध्वाः स्तेभ्यो अस्तु तेनो मृडयन्तु तेनो तेभ्यो च पृथिव्याङ्गे नमन्न विषवः तेभ्यो सुप्रातदश दक्षिणदश प्रतीतदशोतीतदशद्वाः तेभ्यो नमस्तु ते नमन्तु तेनो मृडयन्ते नदकुमादस्थितमेकाङ्गं एतद्मः नमस्ते रुद्रमन्यव उतो ईशवे नमः। बाहुभ्यां मुदाते नमः। जाते रुद्र शिवा तनूरघोरा पापकासने मया नस्तन्वासन्तमया गिरिशं दभिजाकसे जामिजुं गिरिशं दस्तेभिर्व्यक्तस्तवे शिवाङ्गेरित्रतां।